श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासतः। युधिष्ठिर उवाच। किमेकं देवतं लोके किं वाप्येकं परायणम् अस्तवन्तः कं कर्मचन्तः प्राप्तिः युर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुक्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्तवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् अस्तुवन्न पश्यन् यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्तुवन्नित्यं सर्वदुःखादि वो भवेत्। ब्राह्मणं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽतोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् अस्तर्वैचरणिः सदा। परमं वो महेत्तेजः परं यो महत्तपः परं वो मद्ब्रह्मं परं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादिः युगामुगे गमे यस्मिष्टं प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नामसहस्रं मे शृणुः पापभयावहम्। यानि नामानि गौणानि विख्यातानानि महात्मनः ऋषभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वस्तरणकारो भूतभव्यभवप्रभु भूतकृत भूतभृद्य भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परां गतिः। अव्ययः पुरुषः साक्षी क्षेत्रयोगेश्चक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंही वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्धृतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमम्। अप्रेमेयो ऋषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टा अस्तविष्टस्थो वीरो ध्रुवः। अग्राह शाश्वतः कृष्णो लोहिताक्षः प्रदर्तनत् प्रभूतस्त्रिकीकुपाधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूर्गर्भो माधवो मधुसूदनः। ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मः विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरुच्यते। वृषाक पिरमेयात्मा सर्वयोगविनिःसितः वसुर्भुः सुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरार्भर्भुः विश्वः योनिः शुचिस्रवा। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपा सर्वगः सर्वविद्या भानु वृषसेनो जनार्दनः। वेदो वेदव्यङ्गो वेदाङ्गो वेदवित्कविः
लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृताः चतुरात्मा चतुर्ब्रूयः चतुर्दृष्टः चतुर्भुजः भ्राजरुष्टोर्जनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसः उपेन्द्रो वामनः प्राशुर्मोहो शुचिर्युर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा निगमो यमः वेदो वैदः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुति अनिर्देश्यः वपुः श्रीमान् मेयात्मा महादृढ महेशाश्वसासो महिर्भर्ता श्रीनिवासः सतां गति अनिरुद्धः सुरानन्दो गोविंदो गोविदाम्पतिः मरचिर्धर्मणो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापति अमृत्युः सर्वदिकः सिंहः संघाता सन्धिमान् स्थिरः अजो दुर्मर्शनो शास्ता विश्वस्तात्मा सुरारियः गुरुर्गुरुतमो धाम सत्यः सत्यः पराक्रमः निमिषो अनिमिषः स्वर्गि वाचस्पतिरुदारधि अग्रणी मणिः श्रीमान् न्यायो नेता समीरणः सहस्रबूर्धा विश्वात्मात्मा सहस्ताक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रदर्दनम् अह संवर्तको बहिन निलवो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधिक् सत्कर्ता सत्कृतः साधुर्जरुर्नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकृक्षुवि सिद्धार्थः सिद्धसंकल्पः सिद्धदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विस्परवा वृषोधरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो स्तुतिर्धरः प्रकाशात्मा प्रतापवान् सिद्धिद्धः अस्पृष्टाक्षरो मंत्रः सश्चंद्राशुर्भास्करदुतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः अघो असोधदं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामः कामकृतः कान्तः कामः कामप्रदः प्रभु युगाद्रिकृत युगावृतो नेकमायो महाशनः अदृश्यो अव्यक्त रूपश्च सहस्रजित नन्तजित इष्टो अविशिष्टः श्रेष्ठः श्रीखंडे नहुसो वपुषः क्रोधः क्रोधकृतकर्ता विश्वरबाहो महीधर अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधि रधि स्थानम प्रमत्तः प्रतिष्ठितः अस्कंदः अस्कंदरो युर्धो वरदो वायुवाहन वासुदेवो बृहदा भानुरादीव पुरंदरः अशोकस्तारणास्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतारवरतः पद्मी पद्मः निधीक्षणः पद्मनाभो अरविंद्राक्ष पद्मगर्भः शरीरभृत् महारथिर्धरोर्विधात्मा महोक्षो गरुडध्वजः अतुलः शरभूर्भीमः समयज्ञो हविर्भरिः सवर्षलक्षणः लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करुणं कारुणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्था नदो ध्रुवः परद्भिः परम स्पृष्टुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शतिर्मतां श्रेष्ठो धर्मो धर्मः विदितवः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः प्रथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोधज ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरस्थाणु प्रमाणं बीजमभ्यम् अर्थो अनर्थो महाकोशो महाभोगो महाधन अनिर्णहस्थविष्टो भूर्धर्मः युपो महामख नक्षत्रनेमिर्नक्षर्ति क्षमः क्षामः समीहन यज्ञ इज्यो महज्जेयश्च क्रतुः सर्त्रं सतां प्रतिं
सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहो विदारणः स्वापनः स्ववशो वापि नैकात्मा नेक कर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुरुः धर्मकृत धर्मी सदस्थक्षरमक्षरम् अभिज्ञाता सहस्रांशो विरधाता कृतलक्षणः गभ अस्ते तनेमि स्तवस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो कोपितर्गुरुप्ता ज्ञानगम्यः पुरातनः शरीर भृतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतः सोमः पुरजीतः पुरुषोत्तमः विनयोजयः सत्यसंघो दाशाह सात्वतां पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिरन्तात्मा महोदधीशयुत्कृतः अजो महार्गः स्वभावो जिता मित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मात् विक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदनीपति त्रिपद श्री दशाध्याक्षो महासिंह कृतान्कृत महावराहो गोविंदः सुषेणः कनकांधकी गुरुभो गभीरो गहनो गुप्तचक्र गदाधर वैधा स्वांगो अजितः कृष्णो दृढ़ संकर्षणोषितः वर्णो वारणो वृक्ष पुष्कराक्षो महामना भगवान भग हानंदी वनमाली हलायुध आदितो ज्योतिरादित्य सहिष्णुगर्ते सत्तमः सुधन्वा खंड पर दृशारणो द्रविड़प्रदः द्विस्भृगः सर्वदिगः व्यासो वाचस्पतिरयोनिज त्रिसामा सामगः सामः निर्वाणं भेषजं भिषक् संन्यासकृक्षवः शांतो निष्ठा शांतिपरायणं शुभांगः शांतिदः सृष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता भिक्षाभो विषप्रिय या निर्वतिः निर्वातात्मा संक्षेप्ता क्षेम कृष्ण श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतांबरः श्रीशः श्रीनिवासः श्रीनिधि श्रीभावनः श्रीधरः श्रीकः श्रेयः श्रीमाल्लोकत्रयाश्रय सर्वक्षः सर्वंगशतान्नान्दो नंदीर्ज्योति गणेश्वरः विजेतात्मा विधेयात्मा सत्कीर्तिश्छन्न संशयः उदीर्णः सर्वतश्छुरनीश शाश्वत स्थिरः भूषयो भूषणो भूर्तिर्विशोकः शोकनाशनः अर्चिसास्मन चितः कुंभो विशुद्धात्मा विशोधन अनिरुद्धो अप्रतिरथ प्रबुद्धो मित विक्रम कालनेमि निहावीर शौरी शूर जनेश्वर त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरि कामदेव कामपाल कामी कांत कृतागम अनिर्देशयन वपु विष्णु वीरांगनंतो धनंजय ब्राह्मणो ब्राह्म कृत ब्रह्मा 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 विवर्धन ब्रह्मा विद ब्राह्मणो ब्राह्मणी ब्राह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महार्यज्वा महायज्ञो महाहवि अस्तवः प्रिय स्रोतम अस्तुति स्तोतारण प्रिय पूर्ण पूर्यता पुण्य पूर्णकृतर नामय मनोज वस्त्रेतकरो वसुरेता वसुप्रद वसपदो वासुदेवो वासुरभ सुमनामहवि सदगतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायण शूरसेनो यदुश्रेष्ठ सन्निवासः युष्यामुनः भूतावासो वासुदेवः सर्वांशु निलयोनल दर्पः दर्पदोद्दीप्तो दुर्धरो आथात्मराजः विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमान अनेक मूर्तिर्भक्तव्यः शतमूर्तिं शतानन एको नैकः सबका एकिं यत सत पदन्नुत्वं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णः वर्णो हेमांगो वरांगचन्दनान्दगी वीरः विषमः शून्यो घृताशीरचलाचलश्च अमानी मानदो मान्यो लोकस्वामीति लोकधिक् सुमेधा मेधजो धन्यः सत्तमेधाधराधर तेजो
वृषो दुतिर्धरः सर्वः सत्रं भृताम्बरः प्रगृहो निर्गहो व्यक्रो नैकसिंहो गदाग्रजः चतुर्मूर्ति चतुर्बाहुर्चतुर्व्रीहः चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो अन्यवृत्तात्मा दुर्दयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दूरावासो दुराग्रह शुभांगो लोकसारंगः सतुंस्तनुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वजीव सुवर्णबिन्दुर्दक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महार्गर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोनिलः अमृता शो अमृतवपुः सर्वज्ञः सर्वतोमुखं सुलभः सुव्रतः सिद्धः शत्रुः ज्येष्ठोस्त्रतापनः न्यग्रोधो दोम्बरो अश्वस्तः श्राणुरान्ध्र निषूदनः सहस्राक्षी सप्ततिभुवा सप्तैधा सप्तवानः अमूर्तिर्नघो चिन्तयो भयकृत भयनाशन अरुणोर्बृहत्कृतः स्थूलो गुणभिन्निर्गुणो महान् अघृतः स्वघृतः स्वास्यः प्राङ्वशो वंशवर्धनः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मः परायणः अभिप्रायः प्रियार्होर्हं प्रियकृत प्रीतवर्धन विहाय सगतिर्ज्योतिः सुरुचि मृतभोग बभू रवि विरोचनः सूर्यः सविता रविलोचनः अनंतो हृतभुगः भोक्ता सुखदो नैकजोग्रजः अनिर्वृतः सदामर्षि लोकादिष्टः महद्भूत सनातः सनातनः कपिलः कपिरम्पयः स्वस्तिदः स्वस्तिकृतः स्वस्ति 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 दक्षिणः अरोद्रः कुण्डली चक्री विक्रमयूर्जितशासनः शब्दाल्तिगः शब्दसः शिशिरः शर्वीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिलाम्बरः विदत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुस्तृतीहा पुण्यो दुःस्वप्ननाशनः वीरहा लक्षणः सन्तो जीवन पर्यवस्थितः अनंतरूपो अनंतरश्री जेत मन्युर्भयापः चतुस्तरो गंभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भवो लक्ष्मी सुवीरो सुचिरांगदः जननो जन जन्मादिर् भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्यपथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्तं तत्त्वविदेकात्मा जन्म मृत्युर्जरार्तिगः भूर्भुवः स्वस्तवरुस्रारं सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृत यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधन यज्ञान्तकृत यज्ञगुहामन्न मन्नाद एव च आत्मयोनि स्वयं जातो वैश्वास्वान सा गायन देवकी नंदन सृष्टा क्षितशस्य पापनाशनः सिंह भृन्की करचक्री सांग्र धनवाद गदाधर रथांगाण पाणी रक्षोम्य सर्व प्रणरायुध नम इतीदं कीर्तनेस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या नामशेषेण प्रकीर्तितं यम इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सौमुत्रेह च स मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रो सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् कामान्नवाप्नुयात् कामी प्रजार्थे कामुयात् प्रजां भक्तिमानः यः सदोत्थाय शुभस्तस्तंगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्तो यनुत्तमं न भयं किंचिदाब्रेति वीर्यचेत्
तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपः गुणान्वितः रोगार्तो मोक्ष्यते रोगात् बद्धो मोक्षेत बन्धनात् भयान्मोक्ष्यते भीतस्तु मुच्यहिताग्र आपदः दुर्गाण युत्सीति तरत्यासु पुरुषः पुरुषोत्तमः अस्तु वन्नाम सहस्रेण नित्यं भक्तिः समन्वितः वासुदेवाश्रयो मृत्युः वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्मा सनातनं न वासुदेवभक्तानां शुभं विदते क्वचित् जन्म मृत्युर्जरा व्याधि भयं नैवोपजायते इमम् अस्तव मधीयानः श्रद्धा भक्तेः समन्वितः युज्येतात्म सुख शांति श्रीघृत स्मृति कीर्तभिः न क्रोधो न च मात्सर्य न लोभो न शुभामति भवन्ति कृत्य पुण्यानां भक्तानां पुरुषोत्तमे दौः स चन्द्रार्क नक्षत्राखं दिशो भूमर्महोदधि वासुदेवस्य वीरेण गृहीत्राणि महात्मनः ससुरासुरगन्धर्वः स यक्षोरगराक्षरं जगद्वशे वर्तते तेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं गतिः वासुदेवात्मकः न्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानात्माचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरक्षत् श्रयः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चैदं नारायणो अध्रुवं योगे ज्ञानं तथा सांख्यं विद्या शिल्पादिकृत्कर्म च वेदा शास्त्राणि विज्ञान में तत्सर्वजनार्दनम् एको विष्णुर्महद्भूतं पृथक् भूतान्के एषः त्रिलोकान् व्याप्त भूतात्मा भूतंगे विष्णुभूतभिः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् यः इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमभजं देवं जगतः प्रभवाप्यहं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ओम तत्सदिति श्रीमहाभारते सहस्रशारदां संहिताय वैयासिक्या मानुशासनिके परमाणि भीम युधिष्ठिर संवादे श्री विष्णुर्दिव्य सहस्रनाम स्तोत्रम्।